ऋषिवाच देवासुरमभूद्धमपूर्णमविकसतं पुरा महिषेषूराणामधीते देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलं देवानन्दभूर्महिषासुरः ततः पराजिता देवाः पद्मजोनिं प्रजापतिं पुरस्कृत्य तदास्तत्र जगदीशाकल्पद्धजौ तदा वृत्तं पयोस्तद्वन्महिषासुरनिष्ठितं विदशा तथयामाशु दिवाभवविस्तरं सूर्येन्द्रन्यमिलेन्दूनां यमस्य वरुणस्य च अन्यसञ्चाधिकारं स स्वयमेवाधितिष्ठति स्वर्गानि रक्षिताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मत्या महिषेण दुरात्मना एतद्वः कथितं सर्वमरादिचेष्टितं शरणं च प्रपन्नः स्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां प्रजांशीर्मरुत्सूदनः चकार देवं शम्भुश्च धिक्रीयान्
केले